चक्षुषा दृष्ट्वा स्पृष्ट्वा प्राप्तं ज्ञानं नास्ति, तत् केवलं धूमस्य आधारेण अग्नेः ज्ञानं प्राप्तम्। अतः धूमम् अनु तत्र प्राप्तमिति कारणेन अनुमानम् इति तस्य नामकरणं कृतम्। एवं प्रत्यक्षम् अनुमानम् आगमः इति। आगमः इति तृतीयं प्रमाणम्। आगमः नाम शब्दः। शब्दः सर्वदा प्रमाणं न भवति। यदा वक्ता स्वयं साक्षात्कृत्य अर्थात स्वयं प्रत्यक्षेण अनुमानेन वा तम अर्थं दृढयति, तम अर्थं बुद्धौ स्थापयति, स च यथार्थः भवति, तदा एव तस्य शब्दः प्रमाणं भवति। अर्थात यदा ऋषयः अस्मान् प्रति किमपि उक्तवन्तः तदा ते तान् तान् अर्थान् तानि तानि तत्त्वानि साक्षात्कृत्य अस्मभ्यं बोधितवन्तः। अतः सर्वेषां ऋषीणां शब्दाः अस्माकं कृते प्रमाणं, स एव आगमप्रमाणमिति कथ्यते। परन्तु यत्र मूलवक्ता स्वयं न साक्षात्कृतवान्, नानुभूतवान्, न वा अनुमितवान्, तत्र तस्य शब्दः प्रमाणं न भवति, स शब्दः प्लवते अर्थात बाधितः भवति इति। अनया रीत्या स्वयं इन्द्रियद्वारा यत् अबाधितं ज्ञानं प्राप्यते तत् प्रत्यक्षं प्रमाणं, हेतु बलेन यत् ज्ञानम् अनन्तरं लभ्यते तत्र अनुमानमिति प्रमाणं। यत्र स्वयं प्रत्यक्षेण अनुमानेन वा दृढीकृत्य उच्यते सः शब्दः आगमप्रमाणम् इति रीत्या त्रीणि प्रमाणानि योगदर्शने स्वीकृतानि। एतान्येव प्रमाणानि सांख्यदर्शनेपि कथितानि, तान्येव अत्रापि स्वीकृतानि इति अस्माभिः ज्ञातव्यं। तर्हि एतैः प्रमाणैः योगदर्शने सर्वत्रापि ते विषयाः ज्ञातव्याः भवन्ति। अतः प्रत्यक्ष अनुमान आगमाः प्रमाणानि इति एतेन सूत्रेण तत् कथितं। पुनः सर्वदा प्रमैव भवति इति निश्चयो नास्ति। यदा वयं रज्जुं सर्पं भावयामः, अर्थात रज्जुं दृष्ट्वा सर्पः इति भावयामः, तदा सर्पज्ञानं जातं। यथार्थ अनुभवः अयं न भवितुम् अर्हति। अत्र तु वस्तु तावत् रज्जुः, ज्ञानं तावत् सर्पस्य, अतः अयथार्थ ज्ञानं जातम्, अर्थात अयं भ्रमः इति। पूर्वं प्रमा अर्थात यथार्थः अनुभवः, इदानीं भ्रमः अयथार्थः अनुभवः। अत्र अयथार्थस्य अनुभवस्य कृते विपर्ययः इति एकः शब्दः प्रयुज्यते। विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् इति सूत्रम्। विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम्। विपर्ययः नाम लक्ष्यं, तस्य लक्षणं किं? मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् इति। विपर्ययः इति एका चित्तवृत्तिः। कीदृशी चित्तवृत्तिः? मिथ्याज्ञानमेव। मिथ्याज्ञानम् अर्थात बाधितं ज्ञानम्, अयथार्थं ज्ञानम् इति। तत् कीदृशं भवति? अतद्रूपप्रतिष्ठम् इति। तस्य रूपं तद्रूपं, तद्भिन्नम् अतद्रूपम्, अतद्रूपे प्रतिष्ठा यस्य तत् अतद्रूपप्रतिष्ठम् इति भवति। अर्थात मिथ्याज्ञानं नाम अतद्रूपे प्रतिष्ठम्, अर्थात वस्तुनः यद्रूपं वर्तते तद्रूपे तज्ज्ञानं प्रतिष्ठां न प्राप्नोति इति। पदार्थः भिन्नः, तस्य ज्ञानं च भिन्नम्। अनया रीत्या यदा ज्ञानपदार्थयोः मध्ये वैरूप्यं भवति तदा तस्य ज्ञानस्य भ्रमः इति नाम। योगदर्शने तस्यैव भ्रमस्य विपर्ययः इति निर्देशः। विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् इति। यदा सर्पं दृष्ट्वा अयं सर्पः इति जानाति तदा यथार्थः अनुभवः प्रमा इति।
यदा रज्जुं दृष्ट्वा सर्पः इति बिभेति वदति तदा अतद्रूपं ज्ञानं, यतः तत्र वस्तु रज्जुः इति, ज्ञानं सर्पः इति, अतः सर्पज्ञानम् अतद्रूपप्रतिष्ठं। तेन कारणेन अस्य रज्जोः सर्पज्ञानस्य विपर्ययः इति नामकरणं कृतं। तर्हि वृत्तिसमुदाये प्रमाण, विपर्यय, विकल्प, निद्रा, स्मृतयः इति पञ्चवृत्तयः खलु। तत्र प्रमाणमिति अस्माभिः सम्यक् अवगतं, विपर्ययः इत्यपि अवगतम्। इदानीं विकल्पः इति एका वृत्तिः। विकल्पो नाम शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः इति। शब्दज्ञानम् अर्थात शब्दस्य ज्ञानं शब्दज्ञानं तत् अनुपतितुं शीलमस्य इति शब्दज्ञानानुपाती एतद् विकल्पस्य लक्षणं। परन्तु वस्तुशून्यः तत्र वस्तु न भवति, अर्थात वस्तु नास्ति चेदपि केवलं शब्दस्य आधारेण यत् ज्ञानं जायते तस्य ज्ञानस्य नाम विकल्पः इति। एषा एका चित्तवृत्तिः भवति। अस्माकमपि जीवने बहुषु सन्दर्भेषु एतादृशं ज्ञानं भवत्येव। यथा वस्तुतः वन्ध्यापुत्रः आयाति इत्युक्ते वयं पश्यामः कः आयाति इति। तत्र वन्ध्यापुत्रो न भवति इति अनन्तरं ज्ञायते। आदौ वयं वन्ध्यापुत्रः आयाति इति सम्बन्धं कल्पयित्वा कश्चन आयाति इति वयं भ्रमं प्राप्नुमः। वस्तुतः एतस्य नाम विकल्पः इति। शब्दज्ञान अनुपाती इति। केनचित् उक्तं शब्दम् अनुपतति इदं ज्ञानम्, इयं वृत्तिः। परन्तु वस्तुशून्यः तत्र वस्तु न भवति, पदार्थः न भवति इति। एतादृशप्रयोगान् वयम् अस्माकं सामाजिकजीवनेपि कुर्मः। यथा चैतन्यं पुरुषस्य स्वरूपम्, अत्र चैतन्यमेव पुरुषः, अतः चैतन्यं पुरुषस्य स्वरूपम् इति उक्त्वा केन किं बोध्यते? वस्तुतः यदा एक एव पदार्थः तस्य कृते नामद्वयमपि दत्तं तर्हि नामद्वयेन कस्य निर्देशः कृतः इति पुनः तत्र जिज्ञासा भवति। अतः विकल्पः नाम वस्तुशून्यत्वे अपि शब्दज्ञानस्य कारणेन उत्पद्यमाना एका वृत्तिः इति अस्माभिः ज्ञातव्यम्। शब्दस्य ज्ञानम् अनुसरन्ती या कापि वृत्तिर्भवति तस्याः वृत्तेः नाम विकल्पः। वैशेषिकदर्शने अस्याः वृत्तेः नाम आहार्यज्ञानम् आरोपज्ञानमिति भवति। यथा प्रसिद्धे श्लोके भवति, एष वन्ध्यासुतो याति खपुष्पकृतशेखरः मृगतृष्णाम्भसि स्नातः शशशृङ्गधनुर्धरः इति प्रसिद्धः श्लोकः। अत्र वस्तुतः ये केचन पदार्थाः अत्र कथिताः ते सर्वेपि न भवन्ति। एष वन्ध्यासुतो याति इति उच्यते, तर्हि कश्चन वन्ध्यायाः सुतः गच्छति इति आदौ ज्ञानं भवति, परन्तु तदनन्तरं ज्ञायते यस्याः पुत्रो नास्ति, अपत्यं नास्ति, सा खलु वन्ध्या, तर्हि वन्ध्यायाः पुत्रः कथं भवेत् इति चिन्तनं भवति। एष वन्ध्यासुतो याति खपुष्पकृतशेखरः। खपुष्पं नाम आकाशपुष्पं। वस्तुतः जले वा भूमौ वा पुष्पं भवति चेत् भवतु, परन्तु आकाशे पुष्पम् अकस्मात् कुतः उद्भवेत्? तथापि खपुष्पकृतशेखरः अर्थात् आकाशपुष्पं सः आभरणरूपेण धृत्वा याति इति तस्य वाक्यार्थः। व्याकरणानुसारं शुद्धमपि वाक्यम् अत्र वस्तुतः योग्यताहीनं भवति, यतः एतस्य खपुष्पकृतशेखरस्य अभावः अस्ति। वस्तुशून्यत्वं नाम एतदेव। तथा मृगतृष्णा अम्भसि स्नातः अर्थात् एषः वन्ध्यायाः सुतः कथं गच्छति? मृगतृष्णायाः अम्भसि स्नातः। मृगतृष्णा नाम यत्र जलं भाति न भवति इति।
तर्हि तादृशस्थले अम्भः नाम जलं वस्तुतः न भवति, परन्तु तत्र अम्भसि स्नातः इत्युच्यते। अर्थात् तादृशे मृगतृष्णाजले स्नानं कृत्वा एषः गच्छति इति। कीदृशः पुनः? शशशृङ्गधनुर्धरः, एकं धनुः अपि सः धारयति। कीदृशं धनुः? शशशृङ्गधनुः, अर्थात् शशस्य शृङ्गद्वयेन निर्मितं धनुः, अर्थात् शशस्य शृङ्गेण निर्मितं धनुः इति। परन्तु वस्तुतः तादृशं धनुरेव न भवति। अतः अत्र वन्ध्यासुतो नास्ति, खपुष्पमपि नास्ति, मृगतृष्णाजलमपि नास्ति, शशशृङ्गमपि नास्ति, परन्तु तेषां सर्वेषामपि पदार्थानाम् अत्र सम्बन्धः कल्पितः। तं सम्बन्धं श्रुत्वा वयं तानि वाक्यानि च श्रुत्वा वयमेवं कल्पयामः, कश्चन एतादृश अलङ्कारयुक्तः एतादृशधनुर्धरः कश्चन एवं स्नानं कृत्वा गच्छति इति वयं भावयामः। अत्र तादृशपदार्थानाम् अभावे अपि तादृशं शाब्दिकं ज्ञानं भवति, तस्य ज्ञानस्य नाम विकल्पः इति। अतः एतेन सूत्रेण एतदेव प्रतिपादितं यत् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। तर्हि एतादृशी वृत्तिः केवलम् एतादृश उदाहरणेषु भवति, सन्दर्भेषु भवति, अन्यत्र न भवति इति वा? अन्यत्रापि भवति। यथा दर्शनसाहित्ये शास्त्रे अपि तादृशप्रसङ्गाः भवन्ति यत्र वस्तुतः पदार्थः नास्ति, तथापि व्यवहारः शब्दप्रयोगः क्रियते। यथा चैतन्यं पुरुषस्य स्वरूपम् इति पूर्वमुदाहरणं वयं पुनरेकवारम् अनुशीलयामः। चैतन्यं पुरुषस्य स्वरूपं, वस्तुतः देवदत्तस्य पुस्तकं, रमेशस्य पुस्तकम् इति वयं वदामः। तत्र रमेशः इति कश्चन वर्तते, पुस्तकम् इति किञ्चन वर्तते, द्वयोः अपि सम्बन्धः षष्ठीविभक्त्या सूच्यते खलु। तथा उभयोः अपि सम्बन्धः विभक्त्या सूच्यते चेत् अत्रापि चैतन्यं पुरुषस्य स्वरूपम् इत्युक्ते किं, कस्य स्वरूपं? वस्तुतः चैतन्यमेव पुरुषः, पुरुष एव चैतन्यम् इति यत्र एकमेव वस्तु, तत्र सम्बन्धज्ञानं कथं भवेत्? तथापि प्रायः पण्डिताः अपि एवं प्रमाद्यन्ति, एवं प्रमादं कुर्वन्ति यत् चैतन्यं पुरुषस्य स्वरूपम् इति प्रयोगं कुर्वन्ति। तर्हि एतादृशसन्दर्भेषु विकल्पः इति तादृशी वृत्तिः ज्ञेया भवति। इदानीं प्रमाणं, विपर्ययः, विकल्पः इति तिस्रः वृत्तयः कथिताः। इदानीं वृत्तिः का? नाम निद्रा इति। निद्रा इत्यस्याः वृत्तेः लक्षणं किं? योगसूत्रे एवं कथितम्: अभावप्रत्ययालम्बना वृत्तिर्निद्रा, अभावप्रत्ययालम्बना वृत्तिः निद्रा इति। निद्रा इति लक्ष्यम्, अन्यत् सर्वं तस्याः वृत्तेः लक्षणं। किं लक्षणम्? अभावप्रत्यय आलम्बना या वृत्तिः, तस्याः वृत्तेः नाम निद्रा इति। अभावप्रत्ययालम्बना इत्यत्र अभावस्य प्रत्ययः, अभावप्रत्ययः, अभावप्रत्ययः आलम्बनं यस्याः सा अभावप्रत्ययालम्बना इति। अर्थात् यस्याः चित्तवृत्तेः आलम्बनम् अभावप्रत्ययः भवति, सा चित्तवृत्तिः निद्रा इति। पुनः अस्माभिः चिन्त्यते, अभावप्रत्ययः नाम कः? अभावस्य प्रत्ययः, प्रत्ययः नाम कारणम्, अभावस्य कारणम् इति अभावप्रत्ययः। अभावस्य इत्यत्र कस्य अभावस्य? वृत्तीनाम् अभावस्य। कासां वृत्तीनां? सात्विकीनां राजसीनां च वृत्तीनाम् अभावस्य कारणं। कारणं किं भवति तासां वृत्तीनां? यस्य कारणेन सात्विकवृत्तयः न भवन्ति, राजसिकवृत्तयः न भवन्ति, तत् कारणं किम्?
तत् तमः तमोगुणः इति। अतः अभावप्रत्ययः इति तमोगुणः सूच्यते। अभावप्रत्ययः आलम्बनम् इत्यस्य अर्थः तमोगुणः आलम्बनम् इति। तर्हि तमोगुणः आलम्बनं यस्याः वृत्तेः सा वृत्तिः किं नाम्ना व्यपदिश्यते? सा वृत्तिः निद्रा इति नाम्ना व्यपदिश्यते। अतः तमोगुणम् आधारीकृत्य या मनसः वृत्तिर्भवति सा वृत्तिः निद्रा इति सूत्रस्य अर्थः। अत्र निद्रा इति नितरां द्रा कुत्सिता गतिः। द्रा कुत्सितायां गतौ इति खलु निर्देशः। अतः द्रा नाम कुत्सिता गतिः। नितरां कुत्सिता गतिः तमोगुणस्य प्राबल्येन मनसः एतादृशी कुत्सिता गतिर्भवति तर्हि तस्याः नाम निद्रा इति। वस्तुतः इदानीं जाग्रदवस्थायां मनसि क्वचित् रजोगुणः, क्वचित् सत्वगुणः, क्वचित् तमोगुणः, अनया रीत्या तस्य गुणस्य प्राबल्यं भवति। सर्वेषां गुणानां तु साम्यावस्था एकदा न भवति, परन्तु यस्य गुणस्य यस्मिन् क्षणे यादृशं प्राबल्यं भवति तस्य गुणस्य तदा प्रभावः भवति। अतः यदा सत्वगुणः अस्माकं मनसि अधिकमात्रया भवति तर्हि तदा सत्वं लघुप्रकाशकम् इति सांख्यकारिकासु कथितं। तद्रीत्या तदा अस्माकं मनः किञ्चित् लाघवं प्राप्नोति, किञ्चित् ज्ञानं प्राप्नोति। अनया रीत्या किञ्चित् चित्तं तद्दिशि प्रवर्तते। यदा रजोगुणः अधिकः तदा मनसि किं भवति? इष्टम् उपष्टम्भकं चलं च रजः इति लक्षणकथितरीत्या तदा रजोगुणस्य आधिक्ये मनसि चञ्चलत्वं भवति, मनसि उपष्टम्भकत्वं भवति, अर्थात् सर्वमपि सम्यक् स्तभ्नाति। अनया रीत्या रजोगुणस्य प्रभावः भवति। यदा तमोगुणः अधिकः भवति तदा मनसि किं भवति? तदा तु गुरुवर्णकमेव तमः इति कथितरीत्या तत्र गौरवं, भारः, वर्णकम् इति आच्छादनं, ज्ञानस्य आच्छादनम्, अज्ञानम् इति तस्य प्रभावः भवति। अनया रीत्या त्रयाणामपि गुणानां प्रभावः अस्माकं मनसः उपरि भवत्येव। परन्तु एते सर्वे अपि गुणाः परस्परं सम्मिश्रिताः, परस्परं समर्थयन्तः, परस्परं कार्यं साधयन्तः भवन्ति। प्रदीपवच्च अर्थतो वृत्तिः इति खलु सांख्यदर्शने कथितम्। अर्थात् यथा दीपः प्रकाशयति सर्वं वस्तु, परन्तु वस्तुतः दीपः नाम कः? तत्र वर्तिका भवति, तैलं भवति, अग्निर्भवति, ज्वाला। तर्हि अत्र एवं वस्तुतः पृथग्रीत्या तु यदि केवलं वयं वर्तिकां स्वीकृत्य अग्नौ स्थापयामः, अग्निसम्बन्धं कल्पयामः, तत्र तु वर्तिका दह्यते, भस्मसात् भवति। यदा अग्नौ साक्षात् तैलं स्थापयामः तर्हि अग्निः वर्धते। परन्तु वर्तिकां तैले स्थापयित्वा तदनन्तरं यदा वयम् अग्निसम्बन्धं कल्पयामः तदा दीपः भवति। तदा सर्वपदार्थाः प्रकाशिताः भवन्ति तस्य प्रकाशे। एवं वस्तुतः परस्परविभिन्नस्वभावाः एते त्रयः अपि गुणाः परस्परं सम्मिल्य एकं प्रयोजनं साधयन्ति इति। अतः अत्र एवं कथ्यते, अभावप्रत्ययालम्बना वृत्तिर्निद्रा इत्यत्र यदा अस्माकं सात्विक्यः वृत्तयः, राजस्यः वृत्तयः न भवन्ति, परन्तु तामसी वृत्तिः जागर्ति, तदा सा निद्रा भवति। सुषुप्तिः इति वयं जानीमः। जाग्रदवस्थायाम् इन्द्रियद्वारा ज्ञानं भवति, स्वप्नावस्थायाम् इन्द्रियाणां प्रवृत्तिः न भवति, तथापि मनसि व्यापारः प्रचलत्येव। अतः यदा मनः केवलं प्रवर्तते,
सा स्थितिः स्वप्नावस्था इति भवति। यदा जागृतावस्थापि न भवति, अर्थात इन्द्रियाणां व्यापारो न भवति, स्वप्नावस्था न भवति, मनोव्यापारो न भवति, तदा तमोगुणस्य आधिक्येन सर्वविधस्य व्यापारस्य अभावे केवलम् एकम् अविद्या मात्रं भवति। तस्याः वृत्तेः नाम निद्रा इति। वस्तुतः समाधौ एषा निद्रा अपि परिहर्तव्या। तमोगुणकारणेन निद्रा भवति चेत् तद् ध्यानम् इति न चिन्तनीयं। ध्याने सत्त्ववृत्तिर्भवति, अत्र तमोवृत्तिर्भवति, अतः द्वयमपि भिन्नम् इति अस्माभिः ज्ञेयम्। अत्र काचन शङ्का भवेत् यत् सर्वत्रापि वृत्तीनां लक्षणकथनसमये वृत्तिः इति शब्दः न प्रयुज्यते। यथा वयं पूर्वसूत्रं पश्यामः, शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। तत्र वस्तुशून्या वृत्तिः इति वृत्तिशब्दः न स्वीकृतः। अन्यत्रापि प्रमाणानां कथनसमयेपि वृत्तिः इति शब्दः न स्वीकृतः। परन्तु अस्मिन् सूत्रे अभावप्रत्ययालम्बना इत्युक्त्वा वृत्तिः निद्रा इति कथितं खलु। तर्हि अत्र वृत्तिः इति शब्दस्य प्रयोगस्य कारणं किं, प्रयोजनं किम् इति जिज्ञासा भवेत्। तर्हि शास्त्रे एवं कथ्यते यत् निद्रायाः वृत्तिरूपत्वं सर्वैः न स्वीकृतम्। अर्थात् निद्रा नाम काचित् मनसः वृत्तिः इति सर्वे न स्वीकुर्वन्ति। अपरस्मिन् दर्शने तत् तथा न स्वीकृतम्। अविद्यायाः वृत्तिरूपेण कैश्चित्, परिणामरूपेण कैश्चित् स्वीकृतम्। अतः अस्माकं योगदर्शने निद्रा चित्तवृत्तिरेव भवति इति सूचयितुम् अत्र वृत्तिः इति शब्दः बुद्ध्या प्रयुक्तः इति अस्माभिः ज्ञातव्यं। तर्हि निद्रा इति तमोगुणस्य मनसि आधिक्यम् इति लक्षणं। स च तमोगुणः अन्य वृत्तीनाम् अभावं जनयति। अर्थात् तमोगुणस्य आधिक्यस्य कारणेन अन्याः वृत्तयः न भवन्ति इति। पुनः इदानीम् अन्तिमा पञ्चमी वृत्तिः का वदति? अनुभूतविषय असम्प्रमोषः स्मृतिः। स्मृतेः लक्षणं किम्? अनुभूतविषय असम्प्रमोषः। अनुभूतश्च विषयश्च, अनुभूतविषयौ तयोः असम्प्रमोषः अविस्मृतिः इति। वस्तुतः तस्य अलोपः इति अर्थः। तस्य किं नाम? स्मृतिः इति। तर्हि यथा प्रमाणम् इति वयम् आदौ दृष्टवन्तः, प्रमाणम् इत्यपि चित्तवृत्तिः, स्मृतिः इत्यपि चित्तवृत्तिः। अत्र अनुभूतस्य विषयस्य असम्प्रमोषः अर्थात् मनसि तथैव स्थापनम्, अलोपः इति स्मृतिर्भवति। वयमिदानीं पश्यामः, संस्कारजन्यं ज्ञानं स्मृतिः इति खलु अन्यत्र लक्षणं दत्तं। संस्कारजन्यं ज्ञानम् अर्थात् साक्षात् पदार्थसम्बन्धद्वारा जातं ज्ञानं नास्ति। पदार्थसम्बन्धद्वारा यत् ज्ञानं जायते तत्तु अनुभवः इति। अनुभवः किं करोति? अनुभवः एकं संस्कारं जनयति। अर्थात् यदा यदा वयं पदार्थानां सम्बन्धे आगच्छामः तदा अस्माकं मनसि एकः संस्कारः भवति। कालान्तरे पदार्थस्य अभावे अपि सः संस्कारः यदा उद्बुद्धः भवति तदापि एकं ज्ञानं भवति। तस्य ज्ञानस्य नाम स्मृतिः इति। अतः अनुभूतविषय असम्प्रमोषः। अनुभूतः विषयः यदा लुप्तः भवति तदा वयं वदामः विस्मृतम्। परन्तु यदा अनुभूतस्य विषयस्य अलोपः भवति, लोपः न भवति, बुद्धौ सः विषयः तथा तिष्ठति, तर्हि स्मृतिः। परन्तु अत्र इयान् भेदः अस्माभिः अवगन्तव्यः यत् स्मृतौ कियान् विषयः तिष्ठेत्?
यावान् अनुभूतः तावान् स्मृतो भवेद्वा? अस्माभिः एतत् चिन्तनीयं यत् अनुभूतः विषयः यावान् भवति तावान् सर्वोऽपि स्मृतौ न भवति। अतः भवेत् न भवेत्, अधिकं तु न भवेत् इति। अर्थात् यावत् अनुभूतं ततः अधिकं स्मृतौ न भवति, तावद्वा भवेत् ततः न्यूनं वा भवेत् इति। अतः वदन्ति अनुभूतविषय असम्प्रमोषः स्मृतिः इति एका चित्तवृत्तिः। तर्हि इदानीं वयं सम्यक् अनुशीलितवन्तः यत् क्लिष्टाः अक्लिष्टाः अपि वृत्तयः याः पञ्चतयः सन्ति ताः प्रमाण, विपर्यय, विकल्प, निद्रा, स्मृतयः इति। एकैकस्यापि अस्माभिः सम्यक् लक्षणं परिशीलितं यत् प्रमाणम् इति प्रमाकरणं भवति। योगदर्शने त्रीणि प्रमाणानि स्वीकृतानि, तानि च प्रत्यक्षम्, अनुमानम्, आगमः च इति। तथा विपर्ययः नाम भ्रमः, भ्रमोऽपि एका चित्तवृत्तिः। विकल्पः अर्थात् वस्तुनः अभावेपि केवलं शब्दज्ञानम् आश्रित्य जायमाना वृत्तिः इत्यपि अस्माभिः दृष्टं। तदनन्तरं निद्रा, तमोगुणस्य आधिक्यम् इत्यपि अस्माभिः ज्ञातम्। इदानीं स्मृतिः इत्यपि एका चित्तवृत्तिः अस्माभिः ज्ञाता यत् संस्कारबलेन जायमानं ज्ञानम् अनुभवस्य अपेक्षया यत् ज्ञानम् अधिकं न भवति, न्यूनं भवेत्, तत् समानं वा भवेत्, तत् ज्ञानं स्मृतिः इत्यपि अस्माभिः अत्र ज्ञातम्। एवं पञ्चवृत्तयः अत्र सम्यक् प्रतिपादिताः। इदानीम् अग्रिमसूत्रे तावत् एतासां वृत्तीनां निरोधः कथं भवति इति कथ्यते। एताः वृत्तयः सन्ति, यदि एताः वृत्तयः निरोद्धुम् अशक्याः भवेयुः, वयं तासां वृत्तीनां निरोधनं कर्तुमेव न शक्नुयाम, तर्हि शास्त्रस्य प्रयोजनं न भवति। परन्तु शास्त्रम् इदानीम् अस्माकम् आलम्बनदण्डरूपेण स्थित्वा अस्मान् बोधयति यत् एतासां सर्वासामपि वृत्तीनां निरोधः कर्तुं शक्यः। कथम्? अभ्यासवैराग्याभ्यां तन्निरोधः, अभ्यासवैराग्याभ्यां तन्निरोधः। अभ्यासः वैराग्यञ्च अभ्यासवैराग्ये, ताभ्याम् अभ्यासवैराग्याभ्यां तन्निरोधः। तत् नाम तासां निरोधः, तन्निरोधः। तासाम् इति कस्य उल्लेखः? वृत्तीनाम् उल्लेखः। अतः पूर्वकथितानां सर्वासां वृत्तीनां निरोधः अभ्यासेन वैराग्येण च भवति इति अस्य सूत्रस्य अर्थः। किमर्थम्? अभ्यासः किं करोति, वैराग्यं किं करोति? इदानीं वयं पश्यामः, अभ्यासः इति पुनः पुनः करणम्। एकमेव कार्यं वयं पुनः पुनः कुर्मः, सः अभ्यासः भवति। तेन किं भवति? वारं वारं तदेव वयं कुर्मः, तर्हि तत्र अस्माकं निष्ठा भवति। तथा वैराग्यं नाम विरक्तता। विरक्तता यदि भवति तर्हि अस्माकं मनसि क्लेशाः दूरङ्गताः भवन्ति, अस्माकं मनसि प्रसन्नता भवति, अस्माकं मनसि शान्तिर्भवति। अनया रीत्या वैराग्यस्यापि तत्र प्रभावः भवति। एवम् अभ्यासः सततं करणीयः, वैराग्यञ्च वर्धनीयम् इति एताभ्यां द्वाभ्याम् अस्माकं मनसः वृत्तीनां निरोधः भवति इति। तत्र अभ्यासस्य किं लक्षणम्? अभ्यासः कथं कर्तुं शक्यः इत्यत्र तत्र स्थितौ यत्नः अभ्यासः। तत्र तयोर्मध्ये स्थितौ यत्नः अभ्यासः। अभ्यासः नाम यत्नः, प्रयत्नः। कस्य कृते प्रयत्नः? स्थितौ यत्नः। स्थितिं, बुद्धेः विशारदतां, वैशारद्यं प्राप्य तत्रैव भवितुं यदि प्रयत्नः अस्माभिः क्रियते, सः प्रयत्नः
अभ्यासः भवति। एकदा वयं बुद्धेः प्रसन्नतां प्राप्तवन्तः, परन्तु तस्यां प्रसन्नावस्थायां पुनः पुनः भवितुं यदि वयं स्थिरत्वं प्राप्तुं प्रयत्नं कुर्याम, सः प्रयत्नः अभ्यासः इति। अतः अनेन सूत्रेण किं कथ्यते? तत्र स्थितौ यत्नः अभ्यासः इति। तर्हि अभ्यासस्य फलं किम्? अभ्यासे सततं कृते किं सिद्ध्यति इति वयं यदा पश्यामः, तर्हि दर्शने एवं तत्र स्पष्टीकरणं दत्तं। सतत अभ्यासेन अस्माकं विषयस्रोतः खिलीक्रियते इति। विषयस्रोतः खिलीक्रियते इत्यस्य अयमर्थः, अस्माकं विषयेषु यः मनः प्रवाहो भवति सः शनैः शनैः न्यूनीभवति। एवं विषयेषु अथवा विषयान् प्रति मनसः धावनं यद्वर्तते तत् न्यूनीकर्तुम् अभ्यासः करणीयो भवति इति। अतः तत्र स्थितौ यत्नः अभ्यासः इति लक्षितं। स्थितौ यत्नः मनसः प्रशान्तवाहितायाः कृते अयम् अभ्यासः करणीयः भवति। एतेन अभ्यासेन अस्माकं विषयस्रोतः विषयप्रवाहः न्यूनीभवति इति तात्पर्यं वर्तते। इदानीम् एतादृशः अभ्यासः कदा दृढो भवेत् इति पुनः जिज्ञासा भवति। तस्य इदानीम् अग्रिमसूत्रे स्पष्टीकरणं दीयते। स तु दीर्घकाल नैरन्तर्य सत्कारासेवितो दृढभूमिर्भवति। सः अभ्यासः तु दीर्घकाल नैरन्तर्य सत्कार आसेवितः दृढभूमिर्भवति इति सूत्रम्। अयम् अभ्यासः दृढभूमिः भवति। दृढा भूमिः यस्य सः दृढभूमिः। तर्हि अभ्यासः दृढभूमिः इत्यस्य अयमर्थः, अभ्यासः दृढः भवति इति। कदा भवति दृढः? वारं वारम् एकमेव कार्यं वयं कुर्मः तर्हि तत्र अस्माकं दार्ढ्यं भवति, दृढत्वं भवति। परन्तु अत्र योग अनुष्ठाने कदा अस्माकं दार्ढ्यं भवेत्? तद् वदन्ति दीर्घकाल नैरन्तर्य सत्कार आसेवितः। कः आसेवितः? अयम् अभ्यास एव। यदा एतादृशः प्रयत्नः, एतादृशः अभ्यासः दीर्घकालं यावत् क्रियते, दीर्घकालं यावत् आसेवितः भवति, तथैव नैरन्तर्येण आसेवितः भवति, तथा सत्कारैः आसेवितः भवति, तदा एव सः दृढो भवति इति। अर्थात् वयं केवलं कदाचिदेव योगाभ्यासं कुर्मः, अनन्तरं दीर्घकालं यावत् न कुर्मः, केवलं मध्ये मध्ये कुर्मः, तर्हि तस्य योगाभ्यासस्य फलं न भवति इति। अतः दीर्घकालं यावत् करणीयं, तदैव योगानुष्ठानस्य फलं भवति। दीर्घकाल आसेवितः दृढभूमिर्भवति इति एकं वाक्यं सम्पद्यते। परन्तु दीर्घकालं यावत् कृत्वापि कदाचित् फलं न भवेत् यदि निरन्तरं न कुर्याम। अतः इतोपि एकं वाक्यं भवति, नैरन्तर्येण आसेवितः अभ्यासः दृढभूमिर्भवति इति। नैरन्तर्येण अर्थात् विना अन्तरायं। मध्ये यदा विघ्नाः भवन्ति अथवा काश्चन समस्याः भवन्ति, तासां कारणेन यदि वयं योगानुष्ठानात् विरमाम तर्हि अस्माकम् अभ्यासः दृढो न भवति, अनन्तरं योगशास्त्रे प्रतिपादितं फलमपि अस्माभिः न प्राप्यते। अतः तत्र अभ्यासः नैरन्तर्येणापि करणीयः। नैरन्तर्येण कृतः अभ्यासः फलवान् भवति। अग्रे सत्कार आसेवितः, सत्कारैः अपि आसेवितः इत्यर्थः। तर्हि सत्काराः नाम यथा तपः, दानं, यज्ञः, ब्रह्मचर्यम् इत्यादि सत्काराः भवन्ति, सत्कार्याणि भवन्ति। तेषां च निरन्तर अनुष्ठानेन अस्माकं मनः शुद्धं भवति, तर्हि तस्य मनसः प्रशान्तवाहिता भवति इति अस्य तात्पर्यम्।
एवं अभ्यासः स्थितौ यत्नः यदि दीर्घकालं यावत् निरन्तरं कृतः सत्कार्यैश्च आसेवितः तर्हि सः दृढभूमिर्भवति इति अनेन सूत्रेण प्रतिपादितं वर्तते। अस्तु, इदानीम् अभ्यासवैराग्याभ्यां तन्निरोधः इति सूत्रात् वयम् अभ्यासः कः, अभ्यासः कथं करणीयः इति दृष्टवन्तः। परमिदानीं द्वितीयं साधनं यद्वर्तते वैराग्यमिति, तस्यापि इदानीं लक्षणं स्वरूपञ्च अस्माभिः ज्ञेयं भवति। वैराग्यं नाम विरक्तता। तर्हि कीदृशं वैराग्यं भवति? अत्र सूत्रं प्रवर्तते, दृष्टानुश्रविक विषय वितृष्णस्य वशीकारसंज्ञा वैराग्यम्। अत्र एवं सूत्रार्थं वयं पश्यामः, दृष्टाः आनुश्रविकाः च दृष्टानुश्रविकाः। ते के? दृष्टानुश्रविकाः विषयाः। दृष्टानुश्रविक विषयाः इति समासः। दृष्टानुश्रविक विषय वैतृष्ण्यम् अर्थात दृष्टेषु आनुश्रविकेषु च विषयेषु वैतृष्ण्यं, तृष्णाया